जय श्री कृष्ण अध्याय आरोप ओम श्री परमात्मने नमः, श्रीमद् नम गीता, अथ ठष्ठ्याय श्री भगवान वाचा। अना आश्रितः कर्म फलम् कार्यं कर्म करोति यः स्वसंन्यासी च योगी च न यम च क्रियाः यं सन्यासमिति प्रहुर योगन्तं विद्धि संकल्पो योगी भवति कश्चन आरु रुक्षोर्मोनेर योगं कर्म कारणमुच्यते योगारूढस्य

आत्माइवा आत्मनों बंधुर आत्माइवरिपुर आत्मना हां बंधुर आत्मा आत्मन अस्तस्य येन आत्मना दितहां अनात्मन वर्तेत आत्माइवा शृङ्गत्वे जितात्मन प्रशात पर शीतोष्ण सुख दुखेशु तथा मनापमो ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोस्ताश्म कांचन सुहृन् मित्रार्युदासीन मध्यस्थ द्वेष्य समा भू दुर्वि शिष्यते योगी युञ्जीत सततम् आत्मनाम रहसिस्थितः एकाकीयत चित्तात्मा निरासिर परिग्रहः शुचो देशे प्रतिष्ठित्य तिरमासनआत्मनः नचिच्छितं ना नातिनीचं चैलाधिनाकुशोत्तरम् त्रैकाग्रम मन यत चित्तेन्द्रिय क्रिय उपविश्यासने इंजात योगमात्म विशुद्धये समंकाय शिरो ग्रीवन धारयन्न स्थिरः సంప్రేక్ష్య నాసి కాగ్రంస్ దిశానవయన్ ప్రశాంతత్మా విగతభిర్బ్రహ్మచారి వ్రతే మనస్ సంయమ్యమచ్చిత్తో యుసీత మత్పర ఇంజన్నేం సదాత్న యోగి నియతమానసీ నిర్వాణ పరమాం मत्सास्था मधिगच्छति न चश्नतस्तु योगस्थि न चैकांतमानश न तहा न चाति सोपनशीलस्य जाग्रतो न इवचात्युना युक्ताहार विहारस्य युक्तचेष्टास्य कर्मस्व युक्त स्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तं आत्मन्नेवा वतुष्टते निस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेंगते सोपमा योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्ध योगसेवया यत्र चैव आत्मनात्मानं पश्यन् आत्मनि तुष्यति सुखमात्यन्तिकं यत्त बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न ते पश्यति तत्वतः यम लब्धा च परम लाभम् मञ्ज्यते नाधिकं ततः यस्मिन् न दुक्खेन गुरुणापि विचायते तं विद्या दुःख संयोग वियोगं योगसंमितं स निश्चयेन युक्तव्यो योगो निर्विर्ण चेतसा संकल्पप्रभवान् कामास त्यक् सर्वा नेष मनस विनयम्य सतन शनैरुपरमे बुद्धिया धृतिगृहतया आत्मसंस्थ मन न किंचिदिपि चिंत यनलमस्थिं ततस्तो नियम्य आत्मन्य वसंद プラシャントマナサムヒエナイヨーグヌムスカムッタマム उपाय इति सांतरजसं ब्रह्मभूतम कर्मशं युञ्जन्नेवम सदात्मानः योगी विगत कर्मशः सुखेना ब्रह्मसंस्पर्शं अत्यन्तं सुखमश्नुते सर्वभूतस्थआत्मनाम सर्वभूतानि चात्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्व तत्र सर्वे च मयि पश्यति तस्याहं न

यो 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 यम योगस्त्रया प्रोक्तस साम्ये नमः सुदना ये तस्य हन्न पश्यामे चंचलत्वास्थितिं स्थिराम चंचलम प्रमाथि बलवद्रुधम तस्य हन्निग्रहम मन्ये वायोरिवसुदुष्करम श्री भगवाच असंशय महाबाहो मनो दुर्निग्रह चलम अभ्यास तो कौंतेय वैराग्येण चुह्यते असंयतात्मना योगो दुष्प्राप इति मे मति वश्यात्मना यतत शक्यो वापत अर्जुन उवाच

तदन्य संशयस्यस्य चेतनः उपपद्यते श्री भगवानुवाचा पार्थ नैवेहना मूत्र विनाशस्तस्य विद्यते नहि कल्याणकृतस्य दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समाः सुचिनाम श्रीमतंगे हे योगब्रह्मस्तो भिजायेते अथवा योगिनामेव कुले भवति धीमताम ये तद्धि दुर्लभतरा लोके जन मयदी दृशम त्र तुद्धि संयोज लौर्वेहिककते चतो भूय संसि पूर्वाभ्यासेन नंदना पूर्वाभ्यास तेन क्रियसो पिछह जिज्ञासुरपी शब्दब्रह्मा ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध अनेक जन्म ततो याति परं तमस् तपस्विभ्योऽधिको योगी ज्ञानभ्योपि मतोधिकः कर्मभिः साधिको योगी तस्माद् योगी भवा अर्जुन योगि नामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समयेक्तः मनोमतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्री कृष्णार्जुन संवादे आत्म नाम षष्ठो अध्यायः सर्वं श्री कृष्णार्पणमस्तु जय श्री कृष्ण